सम्भाषणसन्देशः 2016 एप्रिल् मासस्य मासपत्रिका बालमोदिनी अपूर्वः अभ्यासक्रमः लेखकः गुणशेखरशर्मा सङ्गीतक्षेत्रे करीमखानवर्यः सुविख्यातः इम्तियाज अहमद्वर्यः गानसमये वाद्यवादनेन करीमखानवर्यस्य साहाय्यं करोति स्म। एकदा रेल्वे स्थानके करीमखानवर्यस्य कण्ठस्वरानुकारि सुमधुरं गानं तेन श्रुतम्। इम्तियाजवर्यः स्वरम् अनुसरन् तस्यां दिशि अगच्छत्। तत्र कश्चन तरुणः गाने लीनः आसीत्। तस्य कण्ठमाधुर्यं दृष्ट्वा इम्तियाजवर्यः नितरां सन्तुष्टः। सः तस्य तरुणस्य पार्श्वे उपविश्य वाद्यवादनम् आरब्धवान्। तरुणेन अनेकानि गीतभजनादीनि गीतानि सङ्गीतसुधावर्षणमेव प्रवृत्तं तत्र। जनाः प्रयाणमपि विस्मृत्य आनन्देन सङ्गीतरसम् आस्वादितवन्तः। गानकार्यक्रमस्य अनन्तरम् इम्तियाजवर्यः तं तरुणम् अपृच्छत्, भोः, करीमखानवर्यस्य सङ्गीतकार्यक्रमेषु अपि बहुत्र भवान् मया दृष्टः। भवता सङ्गीताभ्यासः कुत्र कृतः इति। तदा सः तरुणः अवदत्, करीमखानवर्यस्य ध्वनिमुद्रिकाः श्रुत्वा सङ्गीताभ्यासः कृतः मया। करीमखानवर्यस्य सर्वाणि गीतानि अपि गातुं शक्नोमि अहम् इति। तदा इम्तियाजवर्यः तं तरुणं करीमखानवर्य समीपम् अनयत्। तस्य तरुणस्य गानं श्रुत्वा करीमखानवर्यः अपि नितरां सन्तुष्टः। उत्कृष्टं गानं तव, सुमधुरः कण्ठः, श्लाघ्यः परिश्रमः, तव गुरुः कः इति अपृच्छत् करीमखानः। उस्ताद् खान् साहेब् करीमखानवर्यः एव मम गुरुः इति अवदत् सः तरुणः। मया त्वं कदापि न पाठितः एव। एवं स्थिते कथमहं तव गुरुः स्याम् इति आश्चर्येण अपृच्छत् करीमखानवर्यः। तदा इम्तियाजवर्यः अवदत्, तत्र भवतः ध्वनिमुद्रिकां श्रावं सङ्गीताभ्यासः कृतः अस्ति अनेन। एकलव्यसदृशः अस्ति एषः इति। गुरुवर्य, अहं भवतः आशीर्वादं प्रार्थये इति उक्त्वा करीमखानवर्यं भक्त्या नमस्कृतवान् सः तरुणः। तं प्रीत्या आलिङ्ग्य आशिषा अनुगृह्य, भोः, तादृशस्य गुरुत्वं प्राप्तुमपि पुण्यफलम् आवश्यकम् इति उक्त्वा करीमखानवर्यः अपृच्छत्, भोः, तव नाम किम्? कुन्दनलालसैलगः इति मम नाम इति अवदत् सः तरुणः। साधु, सम्यक् अभ्यासं कृत्वा प्रगतिं ख्यातिं च प्राप्नुहि इति हार्दम् अवदत् करीमखानवर्यः। सः कुन्दनलालसैलगवर्यः एव भाविनि काले चलनचित्रगायकत्वेन चित्रनटत्वेन च ख्यातः अभवत्। कथा समाप्ता।